अय्यप्पस्वामी अष्टोत्तरशतनामावलि ॐ श्रीमहाशास्त्रे नमः ॐ विश्ववास्त्रे नमः ॐ लोकशास्त्रे नमः ॐ महाबलाय नमः ॐ धर्मशास्त्रे नमः ॐ वेदशास्त्रे नमः ॐ कालशास्त्रे नमः ॐ महाजसे नमः ॐ गजाधिपाय नमः ॐ अङ्गपतये नमः ॐ व्याघ्रपतये नमः ॐ महाद्युताय नमः ॐ गणाध्यक्षाय नमः ॐ अग्रगण्याय नमः ॐ महागुणगणालय नमः ॐ ऋग्वेदरूपाय नमः ॐ नक्षत्राय नमः ॐ चन्द्ररूपाय नमः ॐ वलाहकाय नमः ॐ दूर्वाय नमः ॐ श्यामाय नमः ॐ महारूपाय नमः ॐ क्रूरदृष्टये नमः ॐ अनामयाय नमः ॐ त्रिनेत्राय नमः ॐ उत्पालाकाराय नमः ॐ कालान्तकाय नमः ॐ नराधिपाय नमः ॐ दक्षमूषकाय नमः ॐ काल्हारकसुमप्रियाय नमः ॐ मदनाय नमः ॐ माधवसुताय नमः ॐ मन्दारकुसुमप्रियाय नमः ॐ मदालसाय नमः ॐ वीरशास्त्रे नमः ॐ महासर्पविभूषिताय नमः ॐ महासूराय नमः ॐ महाधीराय नमः ॐ महापापविनाशकाय नमः ॐ आशिहस्ताय नमः ॐ शरदराय नमः ॐ हलहलधरसुताय नमः ॐ अग्निनयनाय नमः ॐ अर्जुनपतये नमः ॐ अनङ्गामदत्नातुराय नमः ॐ दुष्टग्रहाधिपाय नमः ॐ शास्त्रे नमः ॐ शिष्टरक्षणदीक्षिताय नमः ॐ राजराजार्चिताय नमः ॐ राजशेखराय नमः ॐ राजोत्तमाय नमः ॐ मञ्जुलेशाय नमः ॐ वररुचये नमः ॐ वरदाय नमः ॐ वायुवाहनाय नमः ॐ वज्राङ्गाय नमः ॐ विष्णुपुत्राय नमः ॐ कटकप्राणये नमः ॐ बलोद्युतय नमः ॐ त्रिलोकज्ञानाय नमः ॐ अतिबलाय नमः ॐ कस्तूरीतिलकाञ्चिताय नमः ॐ पुष्कलाय नमः ॐ पूर्णधवलाय नमः ॐ पूर्णलेशाय नमः ॐ कृपालयाय नमः ॐ वनजनाधिपाय नमः ॐ पाशहस्ताय नमः ॐ भयापहाय नमः ॐ बकाररूपाय नमः ॐ पापज्ञाय नमः ॐ पाषण्डरुदिषाय नमः ॐ पञ्चपाण्डवसंरक्षकाय नमः ॐ परपापविनाशकाय नमः ॐ पञ्चवक्तकुमाराय नमः ॐ पञ्चाक्षकपारायणाय नमः ॐ पण्डिताय नमः ॐ श्रीधरसुताय नमः ॐ न्यायाय नमः ॐ कवचिने नमः ॐ करीनामधिपाय नमः ॐ काण्डयुजसे नमः ॐ तर्पणप्रियाय नमः ॐ सोमरूपाय नमः ॐ वन्यधन्याय नमः ॐ सत्पन्दापापविनाशकाय नमः ॐ व्याघ्रचर्मधराय नमः ॐ शूलिने नमः ॐ कृपालाय नमः ॐ वेणुवदनाय नमः ॐ कञ्चुकण्ठाय नमः ॐ करलवाय नमः ॐ किरीटादिविभूषिताय नमः ॐ दूर्जटिने नमः ॐ वीरनिलयाय नमः ॐ वीराय नमः ॐ वीरेन्द्रवन्दिताय नमः ॐ विश्वरूपाय नमः ॐ वीरपतये नमः ॐ विविधार्थफलप्रदाय नमः ॐ महारूपाय नमः ॐ चतुर्भाहवे नमः ॐ परपापविमोचकाय नमः ॐ नागकुण्डलधराय नमः ॐ किरीटाय नमः ॐ जटाधराय नमः ॐ नागालङ्कारसंयुक्ताय नमः ॐ नानारत्नविभूषिताय नमः इति श्रीस्वामी अय्यप्प सम्पूर्णम् यदक्षरपदपृष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव स्वामी अय्यप्पस्वामिने शरणम्